Let's go. कर्णाटकराज्यस्य चिक्कमङ्गळूरुमण्डले शृङ्गेरीक्षेत्रम् अस्ति। एतत् क्षेत्रं तुङ्गानद्याः तीरे शोभते। गिरीणां शृङ्गपङ्क्तिभिः एतद् मनोहरम् अस्ति। अतः एतस्य नाम शृङ्गगिरिः इति। एतदेव कालान्तरे शृङ्गेरी इति जातम्। ऋष्यशृङ्गमुनिः अत्रैव तपः आचरितवान् इति श्रूयते। आदिशङ्कराचार्यः लोकपर्यटनसमये अत्रापि आगच्छत्। सः अत्र नागफणस्य छायां प्राप्य स्थितं मण्डूकं दृष्टवान्। वैरिणः अपि अत्र परस्परं स्नेहभावेन जीवन्ति, एतद् पुण्यक्षेत्रम् अस्ति इति सः चिन्तितवान्। संस्कृतेः रक्षणार्थं शारदापीठं संस्थापितवान् च। एतत् पीठं दक्षिणाम्नायपीठम् इति च प्रसिद्धम् अस्ति। शृङ्गेरीक्षेत्रस्य अधिदेवता शारदा। देव्याः दर्शनार्थं प्रतिदिनं यात्रिकाः अत्र आगच्छन्ति, तुङ्गानद्यां स्नानं कुर्वन्ति, देव्याः दर्शनं प्राप्य अनुग्रहं प्राप्नुवन्ति, सन्तुष्टाश्च भवन्ति। नवरात्रिसमये शारदादेवी सुन्दरम् अलङ्कृता भवति। वस्तुतः एतद्दृश्यं नयनानन्दकरं। देवालयस्य प्राकारे रजतसुवर्णरथोत्सवः च भवति। पूज्यानां स्वामिवर्याणां सन्निधौ शारदादेव्याः विविधाः सेवाः प्रचलन्ति। एतद्द्रष्टुं बहवः श्रद्धालवः भक्ताः देशस्य विविधभागेभ्यः आगच्छन्ति। अत्रत्यः विद्याशङ्करदेवालयः शिल्पकलावैभवेन विख्यातः अस्ति। अस्मिन् देवालये 12 राशिस्तम्भाः सन्ति। एते वैज्ञानिकरीत्या संस्थापिताः। प्रत्येकस्मिन् मासे प्रातःकाले सूर्यकिरणाः निर्दिष्टराशिस्तम्भानाम् उपरि पतन्ति। तुङ्गानद्याः अन्यस्मिन् तटे प्रकृतिरमणीयं नरसिंहवनम् अस्ति। तत्रैव स्वामिवर्याणाम् आवासोऽपि अस्ति। धन्यवादाः।